इयम् आकाशवाणी दिल्ली संस्कृतवार्तायां प्रस्तूयते वार्ता। वार्ताविषयः संस्कृतस्य बालसाहित्यं। वार्ताकारः ऋषिराज पाठकः। संस्कृतभाषायाः साहित्यं वैविध्यपूर्णं दृश्यते। वस्तुतस्तु प्राचीनकालादेव अत्र साहित्ये नैकविभक्तिः दृश्यते। यथा वैदिकं साहित्यं, लौकिकं साहित्यं। वैदिकं साहित्यमपि नैकधा विभक्तं। संहिता, ब्राह्मणोपनिषत् प्रभृतिभिः एतस्य साहित्यस्य विभक्तिर्दृश्यते। एवमेव लौकिकसाहित्यमपि नैकधा विभक्तमस्ति। कदाचित् शास्त्रसाहित्यं, कदाचित् नाट्यसाहित्यं, कदाचित् श्रव्यसाहित्यम्। एवं प्रकारेण अस्माकं परम्परायां संस्कृतसाहित्यस्य विभाजनं नैकधा दृश्यते। परं प्राचीनकालात् एव बालसाहित्यम् इति नाम्ना न किमपि विभाजनं, न किमपि नाम अस्माभिः अवलोक्यते। तर्हि अयं प्रश्नस्तावत् अत्र समुदेति यत् किं नाम बालसाहित्यं, यत् आधुनिके कालेऽस्मिन् एतस्य साहित्यस्य काचित् विच्छित्तिः दृश्यते। वस्तुतस्तु बालसाहित्यम् इति विषयमाश्रित्य वक्तुं शक्यते यत् बालानां साहित्यं बालसाहित्यं। बालानां साहित्यमित्युक्ते बालानां कृते साहित्यं बालसाहित्यं। यदि साहित्यविषये बालानां परम्परां वयं पश्यामः तर्हि अस्माभिः ज्ञायते यत् वाल्मीकिरामायणात् बालानां वर्चस्वं साहित्ये दृश्यते। यथा भगवतः श्रीरामचन्द्रस्य बालौ लवकुशौ रामायणं गीतवन्तौ। एवमेव नैकत्र पुराणादिषु, नैकत्र काव्येषु बालानां विषये वर्णनं प्राप्यते। पुराणेषु बालकृता स्तुतिः, यथा ध्रुवकृता स्तुतिः, प्रह्लादकृता स्तुतिः च प्राप्यते। एवं बालाः अपि कवयः अस्माकं परम्परायां सन्ति, तदपि बालसाहित्यम् इति कथयितुं शक्यते। परम् आधुनिकदृष्ट्या आधुनिककाले बालसाहित्यं किञ्चित् अभिनवं साहित्यं मन्यते। एवम् अस्माभिः कथयितुं शक्यते यत् बालानां मतिः कोमलमतिः भवति, सुकुमारमतयः भवन्ति बालाः। अतः तेषां कृते विशेषरूपेण काव्यस्य प्रणयनं क्रियते। विश्वनाथेन आचार्येण साहित्यदर्पणे काव्यप्रयोजनं कथयता एवं न्यगादि यत् काव्येन पुरुषार्थचतुष्टयप्राप्तिः भवति। किं वेदेन न भवति? भवति, परं नीरसतया भवति। काव्येन तु सरसतया भवति। तर्हि तत्र सुकुमारमतीनां बालानां कृते काव्यस्य उपादेयत्वम् उररीकृतं वर्तते। तर्हि एतत् कथयितुं शक्यते यत् बालसाहित्यम् एव समग्रं साहित्यं। तर्हि एवं प्रकारेण प्रश्नप्रपञ्चः अत्रैव विरमतु। इदानीं प्रस्तूयते आधुनिकदृष्ट्या बालसाहित्यविषयः। वस्तुतस्तु हितोपदेशे श्रीनारायणपण्डितेन एकं पद्यं व्यरचि। तत् पद्यमस्ति यन्नवे भाजने लग्नः संस्कारो नान्यथा भवेत् कथाच्छलेन बालानां नीतिस्तदिह कथ्यते। तत्र हितोपदेशकृता यदुक्तं तस्य भावः वर्तते यत् बालानां कृते यदपि नीतिज्ञानं दीयते तद् ज्ञानं कथाच्छलेन क्रियते। तर्हि कथाच्छलेनैव बालानाम् अवबोधः भवति इति धिया बालसाहित्यस्य दर्शनं तत्र हितोपदेशपञ्चतन्त्रादिषु ग्रन्थेषु अस्माभिः कर्तुं शक्यते। पुनश्च शाकुन्तलं श्रीकालिदासकृतम्, उत्तररामचरितं, भवभूतिकृतम्, एवं नैकानि अन्यान्यपि काव्यानि, नाटकानि च सन्ति यत्र बालानां चित्रणं प्राप्यते। तत्रापि बालविषयः विजृम्भते। तर्हि तत्रापि बालसाहित्यम् अस्माभिः द्रष्टुं सुशकम्। किञ्च आधुनिककाले नैके कवयः, नैके आचार्याः, नैके बालसाहित्यकाराः सन्ति। इदानीं येऽपि कवयः बालसाहित्यकाराः सन्ति तेषु विशिष्य आचार्याः अभिराजराजेन्द्रमिश्रमहाभागाः, आचार्याः राधावल्लभत्रिपाठिमहोदयाः, आचार्याः केशवचन्द्रदासमहाभागाः, आचार्याः हर्षदेवमाधवमहोदयाः,
आचार्याः बनमाली बिश्वाल महोदयाः, आचार्याः गोपबन्धु मिश्र महोदयाः, आचार्याः रवीन्द्र पण्डा महोदयाः, आचार्याः सुकान्त कुमार सेनापति महोदयाः, आचार्याः ऋषिराज जानी महोदयाः, आचार्याः भारतभूषण रथ महोदयाः, आचार्याः राजकुमार मिश्र महोदयाः, आचार्याः नारायणदास महोदयाः, आचार्याः धर्मेन्द्र सिंह देव महोदयाः, आचार्याः पराम्बा योगमाया महोदयाः, आचार्याः कौशल तिवारी महोदयाः, आचार्याः सम्पदानन्द मिश्र महोदयाः, आचार्याः विश्वजिता महापात्र महोदयाः इति एवं प्रकारेण नैके कवयः नैकाः कवयित्र्यः इदानीम् आधुनिके काले संस्कृतसाहित्यं बालसाहित्यसृष्टिपुरस्सरं सेवन्ते। वस्तुतस्तु एतत् बालसाहित्यम् आधुनिकदृष्ट्या अस्माभिः अत्र निश्चितम्। अत्र नैकैः कविभिः यत्किमपि बालसाहित्ये लिखितं तस्य कः विषयः इति विषयम् आश्रित्यापि यत्किञ्चित् अत्र विमृश्यते। आचार्याणां राधावल्लभत्रिपाठिमहोदयानां काव्यमस्ति बालसाहित्यरूपं सोमप्रभं मेघसन्देशं मुक्तिः मानवी इत्यादि रचनाः विलसन्ति। तत्र सोमप्रभम् इत्याख्ये काव्ये लोकचेतना परिलसति। मेघसन्देशाख्ये काव्ये सौरभपात्रमुखेन पर्यावरणचेतना विजृम्भते। मुक्तिः इत्याख्ये काव्ये बालश्रमविषयश्चर्चितः। मानवीत्याख्ये काव्ये बालस्नेहः तत्र परिलसति। एवं नैकेषु काव्येषु बालविषया चेतना तत्र तत्र परिलक्ष्यते। अथापि आचार्याणाम् अभिराजराजेन्द्रमिश्रमहोदयानाम् अपि काव्यानि बालसाहित्यपराणि दृश्यन्ते। तत्र कौमारम् इत्याख्यं काव्यं बालगीतसङ्ग्रहरूपं भवति। तत्र भारतकृषिः उल्लिखिता वर्तते। भारतकृषेः महत्त्वं तत्र समुद्घोषितं। निसर्गशिक्षाख्ये काव्ये परोपकारभावः तत्र चर्चितः। अथापि एका अन्यापि कविता वर्तते, महोत्सवाः सर्वे रमणीयाः। तत्र सर्वधर्मसमभावस्थापना दृश्यते। तत्र पङ्क्तिः वर्तते, महोत्सवाः सर्वे रमणीयाः, क्वचित् त्वदीयाः क्वचिन्मदीयाः, नृत्यगीतचर्चरी मण्डिता सिक्खानां वैशाखी, भगिनीनां सौहार्दसूचिका, स्नेहमण्डिता राखी, गृहे गृहे ननु निखिले राष्ट्रे छविर्दृश्यते स्वीया, ईदोत्सवदिवसे ननु सर्वे विस्मरन्ति निजवैरं, नवसौहार्दमुपेत्य कुर्वते नूतनसख्यं स्वैरम्। एवं प्रकारेण महोत्सवाः सर्वे रमणीयाः इत्याख्या आचार्याणाम् अभिराजराजेन्द्रमिश्रमहाभागानां कविता प्रस्तौति कमपि नूतनम् उल्लसितं भावम्। एवं प्रकारेण अन्येऽपि नैके कवयः सन्ति, यथा केशवचन्द्रदास महाकवयः। तेषां महान्, एकदा, पताका इत्येताः रचनाः विलसन्ति। आचार्याः सुकान्त कुमार सेनापतयः भवन्ति। तेषाम् एकमतिः विजयते इत्याख्या काचित् बालसाहित्यपरा रचना नितान्तं मनोहरते। अथापि राजकुमारमिश्रमहोदयानां जयन्तु वीरसैनिकाः इत्याख्या रचना, पूर्णचन्द्रोपाध्यायमहोदयानाम् आत्मदीपः श्रेयस्कुर्यात्, बन्धनं च इत्यादि कविताः सन्ति। एवं निष्कर्षतः वक्तुं शक्यते यत् बालसाहित्यस्य कश्चित् विशेषविषयः नास्ति। तत्र बालानां कृते शिक्षा एव भवेत्, बालानां कृते शिक्षाप्रदम् एतत् साहित्यं भवेत् इति धिया एव कविभिः एतत् साहित्यं निर्मितम्। अस्तु, इदानीम् इयं वार्ता अत्रैव पर्यवसन्ना भवति। वार्ताकारः आसीत् ऋषिराज पाठकः। धन्यवादाः।